නොමිලේ කියා පසුව මුදල් ඉල්ලා කරදර කරන චීවරධාරීන්ට ගුරුන්නාන්සේලාට, ගුරු මෑණිවරුන්ට ඔබත් හසු වූවාද? ඔබගේ මුදල් නිකරුණේ නාස්ති නොකරන්න. ඔබට අවශ්‍ය ඕනෑම යන්ත්‍ර මන්ත්‍ර ගුරුකමක් සාධාරණ මුදලට කර ගැනීමට කුසුමාවතී ගුරු මෑණියෝ අමතන්න. ස්ත්‍රී පුරුෂ වශී ගුරුකම්, මත්පැන් සදහටම නවතා දීම, නඩු හබ වලින් නියත ජය ලබා දීම, හැරගිය පෙම්වතා පෙම්වතිය දෙපා මුලටම ගෙන්වා දීම, දේපළ ආරක්ෂාව ඇතුළු සියලු ගුරුකම් සාධාරණ මුදලට කර ගැනීමට දැන්ම අමතන්න. කුසුමාවතී ගුරු මෑණියෝ. ඉමෝ, වයිබර්, WhatsApp සඳහා 071 97 60 511. දේව කතා. ඔයත් ඔයාගේ හිතේ තියෙන ආදරය ගැන හිත හිතා තාමත් සැනසුම් සුසුම් හෙළන කෙනෙක්ද? කරපු කියපු කිසිම දෙයක් තාමත් හරි ගියේ නැද්ද? ඔයාගේ හිතේ ඉන්න කෙනාව සදහටම ඔයාගෙම විතරක් කරගන්න ඕනේද? ඉතින් ඔයාගේ හිතේ ඉන්න ඕනම කෙනෙක් හරිම පහසුවෙන් වශී කරගන්න පුළුවන් මෝහිනී දේවියගේ අතිශය බලගතු රහසිගත මන්ත්‍රයක් තමයි අපි අද දේවකතා YouTube නාලිකාවෙන් ඔයාලට ගෙනාවේ. මෝහිනී දේවිය කියන්නේ භස්මාසුර නම් යක්ෂයා විනාශ කිරීමට විෂ්ණු දෙවියන් යොදාගත් විෂ්ණු දෙවියන්ගේ දිව්‍යමය කාන්තා අවතාරය. භස්මාසුර නම් යක්ෂයා විසින් ශිව දෙවියන්ට එරෙහිව බලය හැසිරවීමට උත්සාහ කළ මොහොතේදී ශිව දෙවියන් විෂ්ණු දෙවියන්ගෙන් උපකාර ඉල්ලා සිටි අතර, එහිදී විෂ්ණු දෙවියන් මෝහිනී බවට පරිවර්තනය වී භස්මාසුර ඉදිරියේ පෙනී සිටිනවා. එහිදී මෝහිනියට දැඩි ලෙස ආකර්ෂණය වන භස්මාසුර තමන්ව විවාහ කරගන්නා ලෙස මෝහිනියගෙන් ඉල්ලනවා. මෝහිනිය ඔහුට කොන්දේසියක් ලබා දෙනවා. තමන්ගේ පියවර අනුකරණය කරමින් ඒ ලෙසම නර්තනයේ යෙදෙන්නේ නම් තමන් ඔහුව විවාහ කරගන්න බවට පොරොන්දු වෙනවා. නර්තනයේ අතරතුර ඇය ඇගේ හිස මත අත තබනවා. භස්මාසුර ක්‍රියාව අනුකරණය කරමින් තමන්ගේ හිස මත අත තබාගත් විට ඔහු දැවී අලු බවට පත්වනවා. ඒ ආකාරයෙන් මෝහිනිය භස්මාසුර නම් යක්ෂයාව පරාජය කළ බව ඉතිහාසයේ සඳහන්. ඒ ආකාරයෙන් ඕනම කෙනෙක් ක්ෂණිකව ආකර්ෂණය කර ගැනීමේ සුවිශේෂී හැකියාවක් මෝහිනී දේවියට තියෙනවා. ඉතින් අද අපි ඔයාලට ගෙනාව මෝහිනී දේවියගේ මේ අති ප්‍රබල වශී මන්ත්‍රය හරහා ඔයාගේ හිතේ ඉන්න කෙනාව ආකර්ෂණය කරගෙන ඔයාගේ ආදරය දිනා ගන්න පුළුවන්. මේ මන්ත්‍රයෙන් ප්‍රතිඵල ගන්න ඔයාට කරන්න තියෙන්නේ දවසේ පහසු ඕනම වෙලාවක හිතේ විශ්වාසයෙන් හා භක්තියෙන් දින 21ක් මේ මන්ත්‍රය ශ්‍රවණය කරන එක විතරයි. වීඩියෝවේ මන්ත්‍රය 108 වාරයක් ඇතුළත් කරලා තියෙන නිසා සම්පූර්ණ වීඩියෝවම ශ්‍රවණය කරන්න. අනිවාර්යයෙන්ම මේ මන්ත්‍රය අහන්න ගන්න මුල්ම විනාඩියේ ඉඳලම එතුමියගේ බැල්ම ආරක්ෂාව ඔයාට ලැබෙනවා. මන්ත්‍රය අහන අතරවාරයේදී ඔයාගේ හිතේ ඉන්න කෙනා ගැන මෙනෙහි කරන්න. දින 21ක් යන්න කලින් අනිවාර්යයෙන්ම ඔයාට එයාව ලැබෙනවා. ඒ වගේම මෝහිනී දේවිය පිළිබඳව ඔයාගේ හිතේ තියෙන භක්තිය සහ විශ්වාසය අනුව මන්ත්‍රය අහන්න පටන් ගත්ත මොහොතේම වුණත් යම් යම් ඉඟි ලැබෙන්නත් පුළුවන්. ඒ කෙනා ඔයා දන්න කෙනෙක් නම් ඔයාට කෝල් එකක් වුණත් එන්න පුළුවන්. දේවකතා YouTube නාලිකාවෙන් ඔයාලට ගෙනාපු බොහෝ වශී මන්ත්‍ර වලින් එවැනි ප්‍රතිඵල බොහෝ අය අත්විඳලා තියෙනවා. ඉතින් ඔයාගේ හිතේ ඉන්න කෙනා ඔයාගේම කරගන්න මෝහිනී දේවියගේ ඇල්ම බැල්ම මේ මොහොතේම ලැබේවා කියා දේවකතා YouTube නාලිකාවේ අපි හදවතින්ම ප්‍රාර්ථනා කරනවා. ඉතින් ඔයාගේ ජීවිතේට හැමදාම මේ වගේ වටින වීඩියෝ ගේන දෙස් විදෙස් වැඩිම ප්‍රේක්ෂක පිරිසකගේ ආදරය දිනාගත් දේවකතා YouTube නාලිකාව තාමත් ඔයා සබ්ස්ක්‍රයිබ් කරලා නැත්නම් අපිව සබ්ස්ක්‍රයිබ් කරලම මෙතෙන් සිට බොහොම භක්තියෙන් මේ වශී මන්ත්‍රය ශ්‍රවණය කිරීම ආරම්භ කරන්න. අරි ඕම් මහා මෝහිනී වා වා සර්ව ලෝක වශීකරි කාම යෝගේශ්වරි මෝහය මෝහය ස්වාහා. අරි ඕම් මහා මෝහිනී වා වා සර්ව ලෝක වශීකරි කාම යෝගේශ්වරි මෝහය මෝහය ස්වාහා. අරි ඕම් මහා මෝහිනී වා වා සර්ව ලෝක වශීකරි කාම යෝගේශ්වරි මෝහය මෝහය ස්වාහා. අරි ඕම් මහා මෝහිනී වා වා සර්ව ලෝක වශීකරි කාම යෝගේශ්වරි මෝහය මෝහය ස්වාහා. අරි ඕම් මහා මෝහිනී වා වා සර්ව ලෝක වශීකරි කාම යෝගේශ්වරි මෝහය මෝහය ස්වාහා. අරි ඕම් මහා මෝහිනී වා වා සර්ව ලෝක වශීකරි කාම යෝගේශ්වරි මෝහය මෝහය ස්වාහා. අරි ඕම් මහා මෝහිනී වා වා සර්ව ලෝක වශීකරි කාම යෝගේශ්වරි මෝහය මෝහය ස්වාහා. අරි ඕම් මහා මෝහිනී වා වා සර්ව ලෝක වශීකරි කාම යෝගේශ්වරි මෝහය මෝහය ස්වාහා. අරි ඕම් මහා මෝහිනී. वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय। स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। अरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा। हरि ॐ महामोहिनी वा सर्वलोक वशीकरी कामयोगेश्वरी मोहय मोहय स्वाहा।